आदिष्टवान् यथा स्वप्ने आदिष्टवान् यथा स्वप्ने आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः राम रक्षामि मां हरः राम रक्षामि मां हरः तथा लिखितवान् प्रातः तथा लिखितवान् प्रातः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः प्रबुद्धो बुधकौशिकः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणाम् आरामः कल्पवृक्षाणाम् आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् विरामः सकलापदाम् विरामः सकलापदाम् अभिरामस्त्रिलोकानाम् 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 रामः श्रीमान् स नः प्रभुः रामः श्रीमान् स नः प्रभुः रामः श्रीमान् स नः प्रभुः